ओम नमो भगवते वासुदेवाय। अष्टमस्कंधः अथैकादशोऽध्यायः। श्रीशुक उवाच, अथो सुराः प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जघुनुर्भृशंसाग्रशमीरणादयस्तांस्तान् रणेयैरभिसङ्घताः पुरा। वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छद् यदा वज्रं प्रजाहाहेति चुक्रुषुः वज्रपाणिस्तमाहेदं तिरस्कृत्य पुरः स्थितं मनस्विनं सुसम्पन्नं विचरन्तं महामृधे नटवन्मूढमायाभिर्मायेशान्नो जिगीषसि जित्वा बालानि बद्धाक्षान् नटो हरति तद्धनम् आरुरुक्षन्ति मायाभि रुत्सि सृप्सन्ति ये दिवं तान् दस्यून् विधिनोम्यज्ञान् पूर्वस्माच्च पदादधः। सोऽहं दुर्मायिनस्तेद्य वज्रेण शतपर्वणा शिरो हरिष्ये मन्दात्मन् घटस्वज्ञातिभिः सह। बलिरुवाच, सङ्ग्रामे वर्तमानानां कालचोदितकर्मणां कीर्तिर्जयो जयो मृत्युः सर्वेषां शुरनुक्रमात्। तदिदं कालरशनं जनाः पश्यन्ति सूरयः न हृष्यन्ति न शोचन्ति तत्र यूयमपण्डिताः। न वयं मन्यमानान मात्मानं तत्र साधनं गिरो वः साधु शोच्यानां गृहिणीमो मर्मताडनाः। श्रीशुक उवाच, इत्याक्षिप्य विभुं वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैरहन दाक्षेपैराहतं पुनः। एवं निराकृतो देवो वैरिणा तथ्यवादिना नामृश्यत्तदधिक्षेपं तोत्राहत इव द्विपः। प्राहरत्कुलिशं तस्मा अमोघं परमर्दनः शयानोऽन्यपतद्भूमौ छिन्नपक्ष इवाचलः। सखायं पतितं दृष्ट्वा जम्भो बलिसखः सुहृत् अभ्ययात् सौहृदं सख्युर्हतस्यापि समाचरान्। ससिंहवाह आसाद्य गदामुद्यम्य रङ्घसा जत्रावताडयच्छक्रं गजं च सुमहाबलः। गदाप्रहारव्यथितो भृशं विह्वलितो गजः जानुभ्यां धरणीं स्पृष्ट्वा कस्मलं परमं ययौ। ततो रथो मातलिना हरिभिर्दशशतैर्वृतः आनीतो द्विपमुत्सृज्य रथमारुरुहे विभुः। तस्य तत्पूजयन् कर्म यन्तुर्दानवसत्तमः शूलेन ज्वलता तं तु स्मयमानो हनन् मृधे। सेहे रुजं सुदुर्मरसां सत्त्वमालम्ब्य मातलिः इन्द्रो जम्भस्य संक्रुद्धो वज्रेणापाहरच्छिरः। जम्भं श्रुत्वा हतं तस्य ज्ञातयो नारदादृशेः नमुचिश्च बलः पाकस्
तत्रापे तुस्त्वरान्विताः वचोभि परुषैरिन्द्र मर्दयन्तोऽस्य मर्मसु शरैरवाकिरन्मेघा धाराभिरिव पर्वतम् हरिन्दशशतान्याजौ हर्यश्वस्य बलः शरैः तावद्भिरर्दयामास युगपल्लघुहस्तवान् शताभ्यां मातलिं पाको रथं सावयवं पृथक् सकित्सन्धानमोक्षेण तदद्भुतमभूद्रणे नमुचिः पञ्चदशभिः स्वर्णपुङ्खैर्महेशुभिः आहत्य व्यनदत्सङ्खे सतोय इव तोयदः सर्वतः सरकूटेन शक्रं सरथसारथिं छादयामासुरसुराः प्राविट्सूर्यमिवाम्बुदाः अलक्षयन्तस्तमतीव व्युह्वला विचुक्रुशुर्देवगणाः सहानुगाः अनायकाः शत्रुबलेन निर्जिता वणिक्पथा भिन्ननवो यथार्णवे ततस्तुराषाढिषु बद्धपञ्जरात् विनिर्गतः सा स्वरथध्वजाग्रणीः बभौ दिशाखं पृथिवीं चरोचयन् स्वतेजसा सूर्य इव क्षपात्यये निरीक्ष्य प्रीतनां देवः परैरभ्यर्दितां रणे उदयच्छद्रिपुं हन्तुं वज्रं वज्रधरोरुषा सतेनैवाष्टधारेण शिरसि बलपाकयोः ज्ञातीनां पश्यतां राजन् जहार जनयन् भयं नमुचिस्तद्वधं दृष्ट्वा शोकामर्षरुषान्वितः जिघांसुरिन्द्रं नृपते चकार परमोद्यमम् अश्मसारमयं शूलं घण्टावद्धेमभूषणं प्रगृह्याभ्यद्रवत् क्रुद्धो हतोऽसीति वितर्जयन् प्राहिणो देवराजाय निनदन् मृगराडिव तदापतत् गगनतले महाजवं विचिच्छिदे हरिरिषुभिः सहस्रधा तमाहनन् नृपकुलिशेन कन्धरे रुषान्वितस्त्रिदशपतिः शिरोहरन् नतस्य हि त्वचमपि वज्र ऊर्जितो बिभेदयः सुरपतिनौ जशेरितः तदद्भुतं परमतिवीर्यवृत्रभेत् तिरस्कृतो नमुचिशिरोधर त्वचा तस्मादिन्द्रो बिभेच्छत्रोर्वज्रः प्रतिहतो यतः किमिदं दैवयोगेन भूतं लोकविमोहनं येन मे पूर्वमद्रीणां पक्षच्छेदः प्रजात्यये कृतो निविशतां भारैः पतत्रैः पततां भुवि तपः सारमयं त्वाष्ट्रं वृत्रो येन विपाटितः अन्ये चापि बलोपेताः सर्वास्त्रैरक्षतत्वचः सोऽयं प्रतिहतो वज्रो मया मुक्तोऽसुरेऽल्पके नाहं तदा ददे दण्डं ब्रह्मतेजोऽप्यकारणम्।
इति शक्रम विशीदंत महावागशरीरिणी नायम शुष्कैरथो नार्द्रैर्वधमर्हति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नैवार्द्रशुष्कयोः अतो न्यश्चिन्तनीयस्ते उपायो मघवन् रिपोः ताम दैवीं गिरमाकर्ण्य मघवान् सुसमाहितः ध्यायन् फेनमथा पश्य दुपायमुभयात्मकं न शुष्केण न चार्द्रेण जहार न मुचेः शिरः तं तुष्टुवुर्मुनिगणा माल्यैश्चावाकिरन् विभुम् गंधर्वमुख्यौ जगतुर्विश्वावसुपरावसु देवदुन्दुभयो नेदुर्नर्तक्यो नन्दितुर्मुदा अन्येप्येवं प्रतिद्वन्द्वान् वायुवग्निवरुणादयः सुदयामासुरस्त्रौघैर्मृगान् केसरिणो यथा ब्रह्मणा प्रेषितो देवान् देवर्षिर्नारदो नृप वारयामास विबुधान् दृष्ट्वा दानवसंक्षयम् नारद उवाच भवद्भिरमृतं प्राप्तं नारायण भुजाश्रयैः श्रिया समेधिताः सर्व उपारमत विग्रहात् श्रीशुक उवाच संयम्य मन्युसंरम्भं मानयन्तो मुनेर्वचः उपगीयमानानुचरैर्ययुः सर्वे त्रिविष्टपं ये वसिष्ठारणे तस्मिन् नारदानुमतेन ते बलिं विपन्नमादाय अस्तं गिरिमुपागमान् तत्राभिनष्टा वयवान् विद्यमानशिरोधरान् उसना जीवयामास सञ्जीविन्या स्वविद्यया बलिश्चोशनसा स्पृष्टः प्रत्यापन्नेन्द्रियस्मृतिः पराजितोऽपि नाखिद्यल् लोकतत्त्वविचक्षणः ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे देवासुरसंग्रामे एकादशोऽध्यायः श्रीकृष्णार्पणमस्तु।